अथ पञ्चविंशोऽध्यायः शौनकवच कपिलस्तत्त्वसङ्ख्याता भगवानात्ममायया जातस्वयमजः साक्षात् आत्मप्रज्ञतये नृणाम् न ह्यस्य वर्षमणः पुंसाम् वरिं नः सर्वयोगिना नःस्य वर्ष्मणः पुंसां वरिं नः सर्वयोगिनां विश्रुतो श्रुतदेवस्य भूरितृप्यन्ति मे सवः यद्यद्विधत्ते भगवान् स्वच्छन्दात्मात्म मायया तानि मे श्रद्धदानस्य कीर्तन्यान् यान्यनो कीर्तय सुत वाच द्वैपायन पायनसकस्त्येवं द्वैपायन द्वै मैत्रे मैत्रेयो भगवंस्तथा विदुरं प्रेत आन्वीक्षिक्यां प्रचोदितः मैत्रे उवाच पितरिप्रस्थितेरन्यं मातुप्रियचिकीर्षया तस्मिन् बिन्दुःसरे वास्येद् भगवान् कपिल किल तत् स्वमार्गाग्रधर्षणम् स्वसोतं देवहूत्याह धातो संस्मरति वचः निर्विन्ना नितरां भूमन् न सदिन्द्रियद्धर्षणात् येन सम्भाव्यमाणेन प्रपन्नान्धं तमप्रभो तस्यत्वं तस्य त्वं तमः सोऽन्धस्य स चक्षुर्जन्मनामन्ते लब्धं मे त्वदनुग्रहात् य आद्य भगवान् पुंसामीश्वरो वै भवान् किल लोकस्यत्तमसान्धस्य चक्षुसूर्ययुवोदितः अथ मे देवसम्मोहम् अपाक्रष्टुं त्वमर्हसि यो वग्रहोऽहं ममेति स्मिन् योजितस्त्वया यो वग्रहोहं ममेति एतस्मिन् योजितस्त्वया तं त्वा गताहं शरणं शरण्यं स्वभृत् त्यसंसारतरो कुटारम् जिज्ञासयाहम् प्रकृते पूरुषस्य नमामि वरिष्ठम् मैत्रे वच इति स्वभातोरणिरवत्यमीप्सितम् निशम्य पुंसामपर्वगवर्धनम् धियाभिनन्द्यात्मवतां सतां गतेर्बभाषीश स्मितशोऽभिताननः श्रीभगवानुवाच योग आध्यात्मिकपुंसा मतो अत्यन्तोपरतिर्यत्र दुःखस्य च सुखस्य च तमिमं मे तमिमं ते प्रवक्ष्यामि यमवोचं पुरानघे ऋषीणां श्रोतुकामानां योगं सर्वाङ्गनैपुणम् चेत्त कल्वस्य बन्धाय मुक्तये चात्मनो मतं सक्तं बन्धाय रतं वा पुंसि मुक्तये अहं ममाभिमानोत्थैः कामलो वीतं यदा मनःशुद्धम् अधुक्कमसुखं समं तदा पुरुष आत्मानं केवलं परं निरन्तरं स्वयं ज्योतिर्णीमानमखण्डितम् ज्ञानवैराग्ययुक्तेन भक्तियुक्तेन चात्मना परिपश्यत् युदासीनं प्रकृतिं च हतोजसं न युज्यमानया भक्त्या भगवत्यखिलात्मनि सदृशोऽस्ति शिवपन्था योगिनाम् ब्रह्मसिद्धये प्रसङ्गमजरम् पाशम् आत्मनः कभयो विदुः स एव साधु सुकृतो मुक्षद्वारमपावृतम् तिक्षवः कारुणिकाः सुहृदः सर्वदेहिनाम् अजातशत्रवः शान्ताः साधवः साधुभूषणाः मय्यनन्येन भावेन भक्तिं कुर्वन्ति ये दृढां मत्कृते त्यक्तकर्माणास्त्यक्तस्वजनबान्धवाः मदाश्रया कथामृष्टाः मृष्टाः शृण्वन्ति कथयन्ति च तपन्ति विभिधास्तापा नैतान्मद्गतचेतसः स एते साधवः साध्वी सर्वः सङ्गविवर्जिताः सङ्गस्तेष्वथ ते प्रार्थ्यः सङ्गदोषराहिते स ताम् प्रसङ्गान् मम वीर्यसंविदो भवान्ति हृत्कर्णरसायनाकथाः तज्जोषणादाश्वपवर्गवर्त्मणि श्रद्धारतिर्भक्तिरनुक्रमिष्यते भक्त्या पुमाञ्जातविराग इन्द्रियद्दृष्टश्रुतान्मद् चनानुचिन्तया चित्तस्य यत्तो ग्रहणे योगयुक्ता यतिष्यते ऋजुभिर्योगमार्गैः असेवयायं प्रकृतेर्गुणानां ज्ञानेन वैराग्यभिजृम्भितेन योगेन मय्यर् पितया च भक्त्या मां प्रत्यगात्मानमिहागवरुन्धे देवहोतिर्वाच काचिद्वै युचेता भक्तिः कीदृशी मम गोचरा यया पदं ते निर्वाणम् अञ्जसान्वाष्णवा अहं यो यो गो भगवद्भानो निर्वाणात्मं स्तयोदितः कीदृशकृतिच्चाङ्गाणि यतस्तत्वावबोधनम् तदेतन्मे विजानीहे यथा सम्बन्धधीर्हरे सुखं बुद्ध्येयदुर्बोधं योषा भवदनुग्रहात् मैत्रे वाच विदिद्वार्थं कपिलो मातुरितं चात्तस्नेहो यत्र तन्वाभिजातः यं यत्प्रवदन्ति साङ्ख्यम् प्रोवाच वैभक्तिविता न योगम् श्रीभगवानुवाच देवानाम् गुणलिङ्गाना मानुश्रविककर्मणा सत्वये वैकमनसो वृत्तिस्वाभाविकी तु या णिमित्ता भगवते भक्तिसिद्धेर्गरीयसी जरयत्याशु याकोशं नि यथा नैकात्मतां मे स्पृहयन्ति केचिन्मत्पादसेवाभीरता मदीहा येन यतो भागवता प्रसज्य सभाजयन्ते मम पौरुषाणि पश्यन्ति ते मे रुचिराण्यम् वसन्तः प्रसन्नवक्त्रारुणलोचनानि रूपाणि दिव्याणि वरप्रधानि साकं वाचं स्पृहणीयां वदन्ति तैर्दर्शनीया वयवैरुदारविलासः शिक्षितवामसूक्तैः हृतात्मनो हृतप्राणांश भक्तेर् अणिच्यतो मे गतिमण्वीं प्रयुङ्क्ते अथो विभूतिं मम माया वीनस्ताम् ऐश्वर्यमष्टाङ्गमनुप्रवृत्तम् श्रियम् भगवतीं वा स्पृहयन्ति भद्राम् परस्य मे तेष्णुवते तु लोके नः कर्हि चिन्मत्पराशान्तरूपे नङ्क्ष्यन्ति नोमे निमिषो लेडिधेतिः येषामहं प्रिय आत्मा सुतश्च सखा गुरुः सुहृदो दैवमिष्टम् इमं लोकं तथैवामुमात्मा नो मुभयायिनम् इमं लोकं तथैववाम् ओमात्मानमुभयायिनम् आत्मानमनो ये चेहये राय पशवो गृहाः विसृज्य सर्वान्यांश्च मामेवं विश्वतोमुखम् भजन्त्यनन्यया भक्त्या तान्मृत्यो रते पारये नान्यत्र मद्भगवतः प्रधानपुरुषेश्वरात् आत्मनः सर्वभूतानां भयं तीव्रं निवर्तते मद्भयाद्वापि वातोऽयं सूर्यस्तपति मद्भयात् वर्षतीन्द्रो दहत्यग्निर्मृ त्युश्चरति मद्भयात् ज्ञानवैराग्ययुक्तेन भक्तियोगेन योगिनः क्षेमायपादमूलं मे भयम् एतावानेव लोकेऽस्मिन् पुंसां निःश्रेयसोदयः तीव्रेण भक्ति मनोमय्यर्पितं स्थिरम् इति श्रीमद्भागवते महापुराणे पारमवंस्यां संहितायां तृतीयस्कन्धे कापिलेयोपाख्याने पञ्चविंशोऽध्यायः